योपां पुष्पं वेद पुष्पवान् प्रजवान् प्रसुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजवान् प्रसुमान् भवति य एवं वेद योपाभायतनं वेद आयतनवान् भवति अग्नेर्वा अपाभायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपाभायतनं वेद आयतनवान् भवति वायुर्वा अपाभायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपाभायतनं वेद आयतनवान् भवति असौ वैतपन्नपाभायतनम् आयतनवान् भवति यो मुष्यपदपद आयतनं वेद आयतनवान् भवति आपो वा आमुष्यदपद आयतनम् आयतनवान् भवति स एवं वेद योपाभायतनं वेद आयतनवान् भवति चन्द्रमा वा अपाभायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपाभायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपाभायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति स एवं वेद योपाभायतनं वेद आयतनवान् भवति अज्जन्यो वा अपाभायतनम् आयतनवान् भवति तत्पज्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पज्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपाभायतनं वेद आयतनवान् भवति संवत्सरो वा अपाभायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो पुनां प्रतिष्ठवेद स प्रतिष्ठितां वेद प्रत्यविष्टते राजाधिराजाय प्रसन्नसाहिने नमोऽयं वै श्रवणाय कुर्महे समे कामान् दगामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः।